णमो नमो सिद्धिसावणम। यह विशाफहार स्तोत्र है जिसके रचयिता हैं धनंजय कवि। स्वात्मा स्थितः सर्वगतः समस्ता व्यापार वेदी विनिवृत्त संगा प्रवृत्त कालोप्यजरो वरेण्या पायाद पुरुषः पुराणा परेर्चिन्त्यं युगभारमेकः स्तोतुं वहन्योगिभिरप्यशक्या स्तुत्योदमेशो वृषभो न भानो किमप्रवेशे विशति प्रदीपा तत्याज शक्रः शकनाभिमानम् नाहं त्यजामि स्त्वनानुबन्धम् स्वल्पेन बोधेन ततोऽधिकार्थं वातायनेनैव निरूपयामि। त्वं विश्वदृष्ट्वा सकलैर्दृश्यो विद्वान् शेषं निखिलैरवेद्या वक्तुं कियान् कीदृशमेति शक्यः स्तुतिस्ततो शक्तिकथा तवास्तु। व्यापीडितं बालमिवात्मदोषैः रुल्लागतां लोकमवापिपस्त्वं हितावेशणमान्द्यभाजः सर्वस्य जन्तोरसिबालवेद्या दाता न हर्ता दिवसं विवस्वा नद्यश्व इत्युच्चदर्शिताशः सव्याजमेवं गमयत्यशक्त्या क्षणेन दत्सन्भिमतं नताया उपैति भक्त्या सुमुखा सुखानि त्वयि स्वभावाद् विमुखश्च दुःखं सदा वदातदितिरेकरूपस्तयोस्त्वमादर्श इवावभासि अगाधताब्दे सयतः पयोधिर्मेरोषतुङ्गा प्रकृतिः स यत्र द्यावा पृथिव्यो प्रथुता तथैव व्यापत्वदीया भुवनान्तराणि तवानवस्था परमार्थतत्त्वं त्वया न गीतं पुनरागमश्च दृष्टं विहाय त्वं द्रष्टुमैषिर्विरुद्धवृत्तोऽपि समञ्जसस्त्वं स्मरः सुदग्धो भवतैव तस्मिन् नुद्धोलितात्मा यदि नाम शम्भो अशीतबिन्दोपहतोऽपि विष्णु किं ग्रह्यते येन भवान् जागः सा नीरजा स्याद् परो भवान् वा तद्दोषकीर्तेव न ते गुणित्वं स्वतोऽङ्गुराशिर्महिमा तोकापवादेन जलाशयस्य कर्मस्थितिं जन्तुरनेकभूमिं नयत्यमुंसा च परस्परस्य त्वं नेत्रभावं हितयो भवाब्धौ जिनेन्द्रनौ नाविकयोरिवाख्या सुखाय दुःखानि गुणाय दोषान्
धर्माय पापानि समाचरन्ति तैलाय बालाः सिकतासमूहम् निपीडयन्ति स्फुटमत्वदीया विशापहारं मणिमौषधानि मन्त्रं समुद्देश्य रसायनं च भ्राम्यन्त्ययो न त्वमिति स्मरन्ति पर्यायनामानि तवैव तानि चित्ते न किञ्चित् कृतवानसि त्वं देवा कृतश्चेतसि येन सर्वं हस्ते कृतं तेन जगद्विचित्रम् सुखेन जीवत्यपि चेत् बाह्यः त्रिकालतत्त्वं त्वमवैस्त्रिलोकी स्वामीति संख्या नियतेर्मीषां बोधाधिपत्यं प्रति न भविष्यम् स्तेनेऽपि चेद्व्याप्स्यदमूनपीदम् नाकस्य पत्युपरिकर्म रम्यम् नागम्यरूपस्य तवोपकारी तस्यैव हेतु ससुखस्य भानो रुद्भिव्रतच्छत्रमिवादरेण क्वापेक्षिकस्त्वं क्व सुखोपदेशः सा चेत् किमिच्छा प्रतिकूलवादा क्वासौ क्व वा सर्वजगत्प्रियत्वं तन्नो यथा तथ्यमवेविजं ते तुङ्गात् फलं यत्तत्किञ्चनाच्च प्राप्यं समृद्धान्धनेश्वरादि निरम्बसोऽप्योच्यतमादिवाद्रे नैकापि निर्याति धुनिर्पयोधे त्रैलोक्यसेवा नियमाय दण्डं ददे यदिन्द्रो विनयेन तस्य तत्प्रातिहार्य भवतः कुतस्त्यं तत्कर्मयोगाद्यदि वा तवास्तु श्रियां परं पश्यति साधु निस्वा श्रीमान् कश्चित् कृपणं त्वदन्यः यथा प्रकाशस्थितमन्धकार स्थायी छते सो न तथा तमस्थम् स्ववृद्धिनिश्वासनिमेषभाजी प्रत्यक्षमात्मानुभवेऽपि मूढा किञ्चाखिलज्ञे विवर्ति बोध स्वरूपमध्यक्षमवेति लोकः तस्यात्मजस्तस्य पितेति देवा त्वामेव गायन्ति कुलं प्रकाश्य तेद्यापि नन्वाश्मनमेत्यवश्यम् पाणौ कृतं हेम पुनस्त्यजन्ति दतस्त्रिलोक्यां पटहो विभूता सुरासुरास्तस्य महांसलाभा मोहस्य मोहस्त्वैको विरोधो मूलस्य नाशो बलवद्विरोधा मार्गस्त्वयेको ददृशे विमुक्ते चतुर्गतीनां गहनं परेण सर्वं मया दृष्टमिति स्मयेन त्वं मा कदाचित्
भुजमालुलोक स्वर्भानुरर्कस्य हविर्भुजोऽम्भः कल्पान्तवातोऽम्बुनिधिर्विघाता संसारभोगस्य व्योमभावो विपक्षिपूर्वाभ्युदयास्तदन्ये अजानतस्त्वां नमता फलं यत् तज्जानतोऽन्यं न तु देवतेति हरिन्मणिकाचिधिया दधानस्तं तस्य बुद्ध्या वहतो न रिक्ता प्रशस्तवाचश्चतुरः कषायैर्दग्धस्य देवा व्यवहारमाहुः गतस्य दीपस्य हि नन्दितत्वं दृष्टं कपालस्य च मङ्गलत्वं नानार्थमेकार्थमदस्त्वदुक्तं हितं वचस्ते निश्मयवक्तु निर्दोषतां के न विभावयन्ति ज्वरेण मुक्तः सुगमास्वरेण न क्वापि वाञ्छा ववृते च वाक्ते काले क्वचित् कोऽपि तथा नियोगा नापूर्याम्बुधिमेत्युदंशु स्वयं हि शीतद्युतिरभ्युदेति गुणा गम्भीरा परमा प्रसन्ना बहुप्रकारा बहवस्तुवेति दृष्टोऽन्यमन्तस्त्वनेन तेषां गुणो गुणानां किमतः परोऽस्ति स्तुत्या परं नाभिमतं हि भक्त्या स्मृत्या प्रणत्या च ततो भजामि स्मरामि देवं प्रणमामि नित्यं केनाप्युपायेन फलं हि साध्यम् ततस्त्रिलोकीनगराधिदेवं नित्यं परं ज्योतिरनन्तशक्तिम् अपुण्यपापं परपुण्यहेतुं नमाम्यहं वन्द्यमवन्दितारम् अशब्दमस्पर्शमरूपगन्धं त्वां नीरसं तद्विषयावबोधम् सर्वस्य मातार्ममे मन्ये जिनेन्द्रमस्मारमनुस्मरामि अगाधमन्येर्मनसाप्यलङ्घ्यं निष्किञ्चनं प्रार्थितमर्थवद्भिः विश्वस्य पारं तमद्रष्टपारं पतिं जनानां शरणं व्रजामि त्रैलोक्यदीक्षा गुरुवे नमस्ते यो वर्धमानोऽपि निजोन्नतो भूत् प्रागण्डशैलाः पुनरद्रिकल्पाः पश्चान्मेरुकुलपर्वतो भूत् स्वयं प्रकाशस्य दिवा निशा वा नाबाध्यता यस्य न बाधकत्वं नालाघवं गौरवमेकरूपं वन्दे विभुं कालकलामतीतम् इति स्तुतिं देवविधाय दैन्यात्
वरं न याचे तमुपेक्ष्य कोऽसि। छायातरुं संशतया स्वता स्यात् कश्छायया चित्यात्मलाभः। अथास्ति दित्सा यदि वो पुरोधस्त्वय्येव सक्तां दिशि भक्तिबुद्धिं करिष्यते देव तथा कृपां मे। को वात्मपोष्ये सुमुखो न सूरी वितरति विहिता यथा कथञ्चित् जिन्विन्ताया मनीषितानि भक्ति। त्वयि तु निविश्या पुनर्विशेषात् दिशति सुखानि यशो धनं जयं च। इति श्रीमद् धनञ्जय कविनां विशाखार स्तोत्रम्।